व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीप्रमृतविषयैरंसि प्लावयन् माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य वयम् इन्द्रे च प्लुतप्रगृह्य अचिनित्यम् आङ्गुर्नासिकच्छन्दसि एतेषां त्रयाणां सूत्राणां विषये विचारः भवति। पूर्वम् इन्द्रे च इति सूत्रम्। काशिकाकारः प्लुतप्रगृह्य अचिनित्यम् इति सूत्रस्य प्लुतप्रगृह्य अचि इत्येव स्वरूपं स्वीकरोति। इन्द्रे च इति सूत्रस्य स्वरूपम् इन्द्रे च नित्यम् इति स्वीकरोति। तथा स्वीकृत्य एतस्य व्याख्यानं विदधाति। अत्र एतस्मिन् सूत्रे अवङ्गस्फोटायनस्य इति सूत्रात् अवङ्ग इत्यस्य अनुवृत्तिर्भवति। अथ च अत्रैव गो शब्दस्यापि अनुवृत्तिर्भवति। तेन अत्र गो शब्दात् इंद्र शब्दे परे अत्र अवङ्गादेशः भवति गो शब्दस्य स्थाने। इत्येवम् अत्र विचारः प्रवर्तितः। अत्र प्रश्नः भवति यस् सूत्रे नित्य इति पदं नास्ति। नित्यम् इति पदं प्लुतप्रगृह्य नित्यम् इति सूत्रे वर्तते। अतएव अत्र काशिकाकारः नित्यम् इति पदस्य अत्र अनुवृत्तिं स्वीकरोति। अन्यथा अवङ्गस्फोटायनस्य इतिवत् इन्द्रे च इति सूत्रस्यापि प्रवृत्तिः वैकल्पिकी एव स्यात् इति धिया अत्र विचारः प्रवर्तते। अत्र तावत् यः विषयः अत्र विचारितः तद्विषये वयं पश्यामः यत् अयं विषयः अवङ्गस्फोटायनस्य इति विषयक एव। यद्यपि यदा अवङ्गस्फोटायनस्य इति सूत्रे अचित्यस्य वयम् अनुवृत्तिं कुर्मः तर्हि गो इन्द्रः इत्यत्रापि तेनैव सूत्रेणैव अत्रापि अवङ्ग आदेशः स्यात्। इन्द्रे च इति सूत्रस्य आवश्यकता एव नास्ति। तत्र नित्यार्थमेव अयम् आरम्भः वर्तते इति वक्तुं शक्यते। यद्यपि अत्र नित्यपदाभावः वर्तते तर्हि नित्यम् इत्यस्य सम्बन्धः अत्र कथं कया रीत्या करणीयः इति विचारः भवति। काशिकाकारः नित्यं पदम् अत्रैव योजितवान्। प्लुतप्रगृह्य अचि इति सूत्रस्य तत्र स्वरूपं स्वीकृत्य नित्यम् इत्यस्य अनुवृत्तिं मन्यते। किन्तु पाणिन्य अष्टाध्याय्यां तावत् प्लुतप्रगृह्य अचि नित्यम् इति सूत्रस्य स्वरूपं दृश्यते। तद्विषये एवं वक्तुं शक्यते इन्द्रे च इति सूत्रे नित्यम् इति पदस्य अनुकर्षणं भवति
तया रीत्या नित्यं प्रवृत्तिः एतत् सूत्रस्य भवितुमर्हति इति वक्तुं शक्यते। इन्द्रशब्दस्य अचि परतः गोः नित्यम् अमङ्ग आदेशः भवति इति सूत्रस्य तात्पर्यं वर्तते। तेन गवेन्द्रः इत्यत्रापि भवति, गवेन्द्रयज्ञस्वरः अत्रापि भवितुमर्हति। अर्थात् इन्द्रशब्दे परे, इन्द्रादौ शब्दे च परे, गवेन्द्रः इत्यत्र गोधन इन्द्रः अत्र इन्द्रशब्दः परे वर्तते। एवं गोधन इन्द्रयज्ञस्वरः इत्यत्र इन्द्रादिशब्दः इन्द्रयज्ञस्वरः इति परे वर्तते। तत् एवं अत्र अनेन सूत्रेण अवगादेशे सति गवेन्द्रः गवेन्द्रयज्ञस्वरः एवं भूताः प्रयोगाः सिद्ध्यन्ति। एवं भूताः विचारः कश्चन अत्र काशिका ग्रन्थे वर्तते एतस्य सूत्रस्य विषये। पश्यामस्तव वयं तावत् भाष्यग्रन्थं भाष्यकारः किं वदति अत्र। भाष्यकारः कथयति इन्द्रे च इति यत् सूत्रे इन्द्रे इति शब्दः वर्तते सह इन्द्रादौ इति वक्तव्यम्। अर्थात् इंद्र शब्दः इंद्रादिपरः भवतु इति तात्पर्यं वर्तते। किमर्थम् इन्द्रे इति शब्दस्य इन्द्रादौ इति व्याख्या कृता भगवता भाष्यकारेण। तदा भाष्यकारः एव तत्प्रयोजनं दर्शयति। इहापि यथा स्यात् गवेन्द्र यज्ञे व्रीहि इति प्रश्नः भवति तर्हि वक्तव्यं तत्तर्हि वक्तव्यम्। अर्थात् इन्द्रादौ च इति सूत्रं भवेन्नाम इन्द्रे इति प्रश्नः भवति। यदा इन्द्रादौ इति सूत्रं स्यात् अथवा इन्द्रादौ इति इन्द्रे इति शब्दस्य अर्थः स्यात् तर्हि गोधन इन्द्रः अत्र कथं स्यात्। यतोहि इन्द्रशब्दः तु स्वयमेव एकाकी वर्तते, इन्द्रादि परत्वं तत्र नास्ति, कथम् अत्र भवितुमर्हेत् इति जिज्ञासायां कैयटः समाधितवान्। यद् व्यविदेशवद्भावेन अत्र इन्द्रशब्दः इन्द्रादिपरः भवेत् तत्रापि पुनः प्रश्नः भवति। यतोहि अत्र यत्र व्यविदेशोद्भावः भवति प्रातिपदिके व्यविदेशभावः न भवति, व्यविदेशोद्भावः प्रातिपदिकेन इति परिभाषा वर्तते। तर्हि कथम् अत्र इन्द्रशब्दे अत्र व्यविदेशोद्भावेन इन्द्रादित्वं स्यात् इति प्रश्नः जागर्ति। तदा कैयटः समादधाति यत् प्रत्यय विधि विषये एव यत्र प्रातिपदिकग्रहणं वर्तते तत्र व्यविदेशभावः न प्रवर्तते। प्रत्यय विधि भिन्न विषय यत्र कुत्रापि व्यविदेशभावः सह प्रातिपदिकेपि भवितुमर्हति इति कृत्वा अत्र यत् इन्द्रशब्दे व्यविदेशभावेन इन्द्रादित्वम् अत्र लभ्यते व्यविदेशभावेन अत्र प्रत्यय विधिः नास्ति अपितु आदेश विधिः वर्तते इति कृत्वा तद् भवितुमर्हति। एवं रूपेण काशिका तत्र प्रदीपकारः एवं भूतम् एतस्य समाधानं कथितवान्। तत्र प्रश्नः भवति यत्र तत्तर्हि वक्तव्यं। भाष्यकारः कथयति इन्द्रादौ इति न वक्तव्यम् इत्यर्थः न वक्तव्यं। तर्हि कथम् अत्र स्यात् नैवं विज्ञाते इन्द्रे च अर्थात् अस्माकम् इन्द्रे च इत्यत्र चकार इति पदेन अचि इत्यस्यापि अनुवृत्तिर्भवति। तदरीत्या इन्द्रे च इति एवम् अस्माभिः न विज्ञायते। तर्हि किं विज्ञायते? अचि भवति। इन्द्रे च इति न विज्ञायते, अचि भवति। अर्थात् अचि परे अमगादेशः भवति। गोशब्दस्य अमगादेशः भवति अचि परे। प्रश्नः भवति कतरस्मिन् अचि परे भवति? तदा उच्यते इन्द्रे च। अत्र इन्द्रे च इति कथनेन प्रश्नः भवति किं विशेषणं किञ्च विशेष्यम्। इन्द्रे अचि इत्युच्यते चेत् तर्हि इन्द्रे इति विशेषणं भवति, अचि इति विशेष्यं भवति। तेन इन्द्रसम्बन्धिनि अचि परे इत्यर्थः भवति। किन्तु सामान्य रूपेण यदा एतस्य विचारः क्रियते
तदा अत्र किम एतस्य स्वरूपं स्यात् इत्यपि विषयः अत्र विचारणीयः भवति। अत्र इंद्र शब्दः विशेषः भवति, अचि शब्दः विशेषणं भवति। तेन रूपेण अत्र किं जायते? अजादौ इंद्र शब्दे परे एवं रूपेण अत्र एतस्य स्वरूपः सिद्ध्यते। किन्तु वास्तविकतः तत्र भाष्यकारः यः प्रतिपादयति तद्रीत्या एवमेव प्रतीयते यत् अच अत्र विशेष्यः भवति, इंद्र शब्दः विशेषणं भवति। तेन अत्र इंद्र संबंधिनी अचि परे गो शब्दस्य अवगादेशः भवति नित्यम् इति एतत् सूत्रस्य अर्थः तत्र सम्पद्यते। अतएव अत्र प्रदीपकारः अपि तथैव व्याख्याति यत् इंद्र शब्दः विशेष्यः अचि इति विशेषणं, सिद्धान्ते तु अज विशेष्यः इंद्र शब्दः विशेषणे तत्र विशेषणं, तदादौ इंद्र शब्दस्थः अज भवति इत्यवं सिद्धि इत्यं रूपेण कैयटः प्रतिपादनवाद। तेन अजादौ इंद्र शब्दे परे एवं अर्थः न करणीयः। तत्र इंद्र संबंधिनि अचि परे गोः अवगादेशः भवति नित्यम् इति एव रूपेण एतस्य व्याख्यानं करणीयम्। भाष्यकारः अपि तथैव अत्र मन्यते। अस्तु तावत् अत्र एवं भूतः विचारः सञ्जातः। साम्प्रतं वयं प्लुत प्रगृह्य अचि नित्यम् इति सूत्रे विचारयामः। यत् प्लुत प्रगृह्य अचि नित्यम् इति सूत्रस्य किं तात्पर्यम्? काशिकाकारः किं वदति एतद् विषये तावद् वयं विलोकयामः। यथा पूर्वम् अस्माभिः उक्तमासीत् यत् काशिकाकारः इन्द्रे च इति सूत्रस्य इन्द्रे च नित्यम् इति स्वरूपं स्वीकरोति। प्लुत प्रगृह्य च नित्यम् इति सूत्रस्य प्लुत प्रगृह्य अचि इत्येवमेव स्वरूपं स्वीकरोति। तेन प्लुताश्च प्रगृह्याश्च प्रकृत्या भवन्ति। अत्र नित्यम् इत्यस्यापि सम्बन्धः भवति पूर्वसूत्रात्। अतः नित्यं प्रकृत्याः भवन्ति इति एवं रूपेण एतस्य अर्थः सम्पद्यते। यथा अत्र देवदत्ता अत्र न्वसि एवं देवदत्त इति शब्दे दूरात् धूते चेतनेन प्लुत विधानं वर्तते। तत्र देवदत्त अत्र न्वसि, यज्ञदत्ता इदमानय, आश्रयादत्र प्लुतः सिद्धः। अत्र आश्रयादत्र प्लुतः सिद्धः। प्रगृह्याः अग्नि इति, प्रगृह्य इति विषये अग्नि इति द्विवचनं, वायु इति द्विवचनं, अग्नि इति वायु इति, कट्वे इति माले इति। एवं उदाहरणम् अत्र प्रगृह्य इत्यस्य वर्तते। अत्र एकः विचारः अत्र काशिककारेण विहितः। युको यणिच् इति सूत्रात् अचि इति पदस्य अनुवृत्तिः सर्वेष्वपि सूत्रेषु प्रायः भवति। तेनैव तस्मादेव इको यणिति सूत्रात् अचित्यस्य अनुवृत्तिः प्लुत प्रगृह्य अचि नित्यम् इति सूत्रेऽपि स्यात्। पुनः एतस्मिन् सूत्रे पृथक्तया अचिग्रहणस्य प्रयोजनं किमस्ति इति प्रश्नः। तत्प्रश्नम् अत्र उत्थाप्य समदधाति काशिकाकारः। अचि इत्यनुवर्तमाने पुनः अजग्रहणम् आदेश निमित्तस्य अचः परिग्रहार्थम्। तत्र आदेश निमित्तस्य अचः परिग्रहः स्यात्। तर्हि प्रश्नः भवति अत्र यः अच् इति पदम् इको यणिच् सूत्रे वर्तते तस्मिन् सूत्रे यज् अग्रहणम् अत्र आदेश निमित्तम् अस्ति न वा इत्यपि विचारः करणीयः। अत्र किञ्चित् हरदत्तः वदति। हरदत्तग्रन्थः एतस्मिन् विषये तत्र ज्ञातव्यं वर्तते। हरदत्तः कथयति यस्मिन् आदेशः विधीयते स एव प्रकृतिभावस्य निमित्तत्वेन परिगृहीतः यथा स्यात्। यस्मिन् आदेशः विधीयते
सएव प्रकृतिभावस्यापि निमित्तत्वेन परिगृहीता स्यात्। एतदर्थम् अत्र अचग्रहणं वर्तते। तेन यथा जानु उ अस्य रुजति जान्वस्य रुजति, अत्र जानु उ अस्य रुजति इत्यत्र यह उ वर्तते तस्य प्रगृह्य संज्ञा भवति, अस्य इति परे तस्य प्रकृतिभावः भवति। यतो हि विकल्पेन तत्र प्रगृह्य संज्ञा भवति, तेन जानु उ अस्य रुजति जान्वस्य रुजति इति तत्र कार्यद्वयम् अत्र भवति। अतएव अचित्यनुवर्तमाने पुनः अधिग्रहणम् आदेश निमित्तस्य अचः, अर्थात अत्र यस्मिन् परे आदेशः विधीयते स एव प्रकृतिभावस्यापि निमित्तत्वेन परिगृहीतः भवेत्। तात्पर्यं किमस्ति? यस्मिन् अचि परे प्रगृह्य संज्ञा भवति, प्लुत विधानं वा भवति, तम एव अचं निमित्तीकृत्य अत्र प्रकृति भावः भवेत्, यत्र तस्तथा भूतस्य अचः ग्रहणम् इति अधिग्रहणस्य तात्पर्यं वर्तते। तेन तद्भिन्नस्य तत्र ग्रहणं न भवति। अतएव अत्र तेनेह न भवति इत्यर्थः। यथा जानु उ अस्य रुजति जान्वस्य रुजति, अत्र उञ इति निपातः। तस्य पूर्वेण सह एकादेशस्य यन्निमित्तं न स प्रगृह्यात् उत्तरः, यस्य ततः परः न स एकादेशस्य निमित्तम् इति प्रकृतिभावाभावात् एकादेश भवत्येव। यदा अचिग्रहणं न क्रियते असति पुनः अधिग्रहणे प्रगृह्या अचि परतः प्रकृत्या भवति इत्यर्थः तत्सम्पद्यते। तदा एवं रूपेण स्वीक्रियमाणे पूर्वेण सह यः विकारः प्राप्तः तस्यापि प्रकृतिभावस्य पुनः अधिग्रहणे तु न भवति। कथं? तत्र एकादेशे कृते तस्य आदिवद्भावात् प्रगृह्य ग्रहणेन ग्रहणात् इको यणचि इति यणादेशः प्रकृतिभावान् न भवति। अत्र पक्षे अत्र किं जायते? पक्षे अत्र मय उयो वो वा इति सूत्रेण अत्र वकारः भवति। अतएव अत्र जानु उ अस्य रुजति जान्वस्य रुजति इति तत्र वर्तते। अत्र मय उयो वो वा इति सूत्रेण पक्षे वकारः संरजातः। तो एवं अत्र तादृशं कल्पनीयं। यतो हि जानु उ इत्यत्र सवर्ण दीर्घे से जानु इति भवति, तो तथा भूतस्य अत्र न भवति। प्रगृह्यात् उत्तरात् परस्य अकारस्य सवर्ण दीर्घत्वं प्रत्यय निमित्तत्वात् अत्र प्रकृतिभावः न भवति। एवं अत्र सवर्ण दीर्घत् अत्र तो अत्र प्रगृह्यात् उत्तरात् परस्य अकारस्य सवर्ण दीर्घत्वम्, अर्थात जानु उ इत्यत्र सवर्ण दीर्घः भवति। एवं रूपेण आदाय अयं विषयः विचारितः। नित्यग्रहणम् इह अनुवर्तते। यतो हि काशिकाकारः इन्द्रे च नित्यम् इति सूत्रस्य रूपं स्वीकरोति, तद्रीत्या एवम् उच्यते नित्यग्रहणम् इह अनुवर्तते। प्लुत प्रगृह्याणां नित्यम् अयमेव प्रकृतिभावः यथा स्यात्, अर्थात अन्येन प्रकृतिभावः न भवति। अन्यः कः सूत्रः येन प्रकृतिभावः अत्र भवितुमर्हेत्? इको सवर्णे शाकल्यस्य ह्रस्वस्य इत्यनेन अत्र प्रकृतिभावः न भवेत् इति कृत्वा एतत् कथनं वर्तते। एवं काशिकाकारः अत्र प्लुत प्रगृह्य नित्यं प्लुत प्रगृह्य अचि नित्यम् इति सूत्रविषये विचारितवान्। पश्यामस्तावत् भाष्यग्रन्थं। भाष्यकारः तस्मिन् विषये किं विचारयति? भाष्यकारः कथयति नित्यग्रहणं किमर्थं? प्रथमः एव प्रश्नः वर्तते, नित्यग्रहणं किमर्थं वर्तते? उत्तरं भवति विभाषा मा भूदिति। वैकल्पिकी प्रवृत्तिः अत्र एतस्य न स्यात्। उच्यते नैतदस्ति प्रयोजनं पूर्वस्मिन्नेव योगे विभाषा ग्रहणं निवृत्तम्, अर्थात इंद्रे च इति सूत्रे एव विभाषा ग्रहणस्य निवृत्तिः संजाता।
अत्र वा इत्यस्य अनुवृत्तिर्न भवति वा छन्दसि इत्यस्मात् केवलम् अवङ्गस्फोटायनस् इति सूत्रे तस्य प्रवृत्तिः वर्तते इति भाष्यकारः पूर्वं प्रतिपादितवान्। तथा तेन पूर्वस्मिन्नेव योगे विभाषा ग्रहणं निवृत्तं तर्हि नित्यमेव कार्यं स्यात् अत्रापि। इदं तर्हि प्रयोजनं प्लुत प्रगृह्याणाम् अचि प्रकृति भाव एव यथा स्यात् यत् अन्यत् प्राप्नोति तन्मा भूत् इत्यर्थः। नित्य ग्रहणम् अतएव कृतं वर्तते, अर्थात् यत् प्रकृति भावः प्राप्नोति कश्चन अन्य कार्य विशेषो भी प्राप्नोति तत्र प्रकृति भावः एव स्यात् यद् अन्यत् प्राप्नोति तन्न भवेत् इत्यर्थः। एतदर्थम् अत्र नित्य ग्रहणं कृतं वर्तते। अतएव अत्र उच्यते इदं तर्हि प्रयोजनं प्लुत प्रगृह्याणाम् अचि प्रकृति भाव एव स्यात् यदन्यत् प्राप्नोति तन्मा भूत् इति। प्रश्नः भवति किमन्यत् प्राप्नोति यस्य वारणार्थम् अत्र नित्यग्रहणं कृतं वर्तते। एतद् विषये भाष्यकारः कथयति शाकलम् शाकलं न इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रेण ह्रस्वसमुच्चित प्रकृतिभावः प्राप्नोति स न भवेत् इति कृत्वा अत्र नित्यमिति ग्रहणम् अत्र कृतं वर्तते। अत्र एतद्विषये अत्र कश्चन अंशः अत्र त्रुटितः पाठः सम्पादकेन योजितः वर्तते। सिन्नित्यसमासयोः शाकलप्रतिषेधं वक्षति स न वक्तव्यो भवति। सिन्नित्यसमासयोः सित नित्यसमासयोः अत्र सित विषये नित्यसमासयोः शाकलप्रतिषेधं वक्षति अग्रे वक्षति स न वक्तव्यः भवति इति ग्रन्थः इति अग्रन्थः इति कैयटः नागेशः कथितवान्। अर्थात् अयं ग्रन्थः भाष्यकारीयः नास्ति अपग्रन्थः वर्तते इति नागेशः कथितवान्। यतोहि एतस्य तादृशः प्रसङ्गः एव न आयाति। प्रसङ्गाभावात् पृथक्तया योजितः अयं ग्रन्थः अत्र प्रसङ्ग्य व्यतिरिक्तत्वात् उपेक्षः इति मतं वर्तते उद्योतकारस्य। अतएव उद्योतकारः कथयति सिन्नित्यसमासयोः शाकलप्रतिषेधं वक्षति स न वक्तव्यो भवति इति अग्रन्थः उपत्यभावादित्याहुः इति कथयति। अत्र कश्चन मतभेदस्यापि प्रदर्शनं वर्तते। कीदृशः मतभेदः तद्विषये पश्यामः वयम्। अत्र तत्र कैयटः कथयति यत् नित्यग्रहणात् अयमर्थः लभ्यते प्लुत प्रगृह्य रूपा एव नित्यं प्रकृतिभावं प्रतिपद्यन्ते न तु रूपान्तरयुक्ता इति। अथवा प्लुत प्रगृह्याणाम् अयमेव प्रकृतिभावः नित्यं भवति न तु सूत्रान्तरेण कार्यान्तरसहितः इति व्याख्यानं कैयटस्य वर्तते। एतद्विषये नागेशः कथयति प्लुत रूपा एव यादृशानां प्रगृह्य प्रवृत्तिः तद्रूपा एव च इत्यर्थः। प्लुत रूपा एव यादृशानां प्रगृह्य प्रवृत्तिः तद्रूपा एव प्रकृतिभावः भवति तात्पर्यम्। नित्यमिति विभाषाधिकार निवृत्तिमूलकम्। नित्यग्रहणं यद्वर्तते तद् विभाषाधिकार निवृत्ते सूचक रूपेण वर्तते। अतएव निवृत्तिमूलकम् इत्यस्तात्पर्यं विभाषाधिकार निवृत्तिः एव मूलम्। मूलशब्दात्र हेतुपरः हेतुः यस्य तत् विभाषाधिकार निवृत्तिमूलकम्। अथवेत्यादिना यद् व्याख्यानं वर्तते
अथवा प्लुत प्रगृह्याणाम अयमेव प्रकृति भावः नित्यं भवति। अत्र तद्विषये कथयति नागेशः। अत्र पक्षे नित्यम् इति योगः विभज्यते। अयम् इत्याद्यहारः प्लुत इत्याद्यनुवर्तते, तेन उक्तार्थलाभः भवति इत्यर्थः। तदैव प्लुत प्रक्रियाणाम् अयमेव प्रकृतिभावः नित्यं भवति, न तु सूत्रान्तरेण कार्यान्तरसहितः इत्यर्थः निष्पद्यते इति उद्योतकारस्य मतं वर्तते। अत्र परेतु इत्यादिना स्वीयम् अरुचिं सूचयति तद्विषये नागेशः कथयति। एवकारार्थ नित्यपदस्य प्रकृत्या इत्यनेन अन्वयेन यथा श्रुत भाष्य सामंजस्ये कैयटोक्तः क्लेशः किमर्थः इति चिन्त्यमित्यः। अर्थात नित्य ग्रहणात् अयम अर्थः लभ्यते। प्लुत प्रगृह्य रूपा एव नित्यं प्रकृति भावं प्रतिपद्यन्ते, न तु रूपान्तरयुक्ता इति यद् व्याख्यानं कैयटस्य भाष्यानुसारि वर्तते, तेनैव सर्वस्य कार्यस्य सिद्धेः सत्त्वात् अथवेत्यादिना यत् पुनः कथनं वर्तते, तेन भाष्यकारीय सिद्धान्तस्य तत्र उपेक्षा भवति। अस्माद्धेतोः अयं क्लेशः, अतः कैयटोक्तः क्लेशः किमर्थः इति चिन्त्यमित्यः रूपेण अत्र स्वीयं व्याख्यानं कथितवान् नागेशः। अत्र किञ्चित् विचार्यते। किम् अथवा इति विचारः यः वर्तते, सः वस्तुतः भाष्यविरुद्धो वा भाष्यानुसारी वा वर्तते। विचारः भाष्यानुसारी वर्तते। किं भवति अत्र? यतो हि भाष्यकारः अत्र कथयति प्लुत प्रक्रियाणाम् अचि प्रकृति भाव एव यथा स्यात्, यदन्यत् प्राप्नोति तन्मा भूत्। अत्र यदन्यत् प्राप्नोति तन्मा भूत् इत्यनेन किं सूच्यते? अनेन सूच्यते प्लुत प्रक्रियाणाम् अयमेव, अर्थात् अनेनैव सूत्रेण यः प्रकृतिभावः विधीयते स एव प्रकृतिभावः अत्र भवतु। नाम केनापि अन्येन सूत्रेण यः प्रकृतिभावः विधीयते स न भवतु इति सिद्धान्तः सूच्यते। स एव सिद्धान्तः भाष्यकारीयः एव अत्र कैयटेन अत्र प्रदर्शितः इति वक्तुं शक्यते। भवतु नाम तर्हि एवं भूतः विद्वान् नागेशः अत्र परेतु इत्यादिना कैयटोक्तः क्लेशः इति कथनस्य किं तात्पर्यम्? एवकारार्थ नित्यपदस्य प्रकृत्या इत्यनेन अन्वयेन यथा श्रुत भाष्य सामंजस्य कैयटोक्तः क्लेशः इति कथनं वर्तते नागेशस्य। अत्र एतस्य मुख्यं तात्पर्यम् इदमेव आयाति यत् भाष्यकारस्य प्लुत प्रक्रियाणाम् अचि प्रकृति भाव एव यथा स्यात् इत्यनेनैव सर्वस्य स्वारस्य लाभे भिन्नतया परिकल्पनम् अधिकं भवति इति कृत्वा सः क्लेशत्वेन उच्यते। अत्र व्याख्यानं यद् वर्तते कैयटस्य तत् भाष्यभिन्नं नास्ति इति कृत्वा तद्व्याख्यानम् उपेक्षं नास्ति। अत्र क्लेश इत्युक्ते लाघवदृष्ट्या क्लेशः कथितः इति वक्तुं शक्यते। अस्तु तावत्। अग्रे तत्र विचारः प्रवर्तते। प्लुत प्रग्रहः च नित्यम् इति सूत्रे अधिग्रहणं किमर्थम्? अधिग्रहणस्य का आवश्यकता? यतो हि अयं प्रश्नः पूर्वं काशिका ग्रन्थे विचारितः अस्माभिः, अधुनापि स एव विचारः प्रवर्तते यत् इकोनिसूत्रादेव अचिति पदस्य अनुवृत्तिरत्र स्यात्, पुनः अत्र अधिग्रहणं किमर्थम् इति प्रश्नः। उत्तरमत्र जातम् अचि प्रकृतिभावः यः स्यात्, अचि परे प्रकृतिभावः यथा भवेत् इति कृत्वा अत्र अचिग्रहणं कृतं वर्तते। प्लुत प्रगृह्येषु अधिग्रहणम् अनर्थकम् अधिकारात् सिद्धम् इति वार्तिकग्रन्थः।
प्लुतग्रहणेषु अच ग्रहणम् अनर्थकम् किं कारणम् अनर्थकम् अधिकारादेव सिद्धम् अर्थात् इको यणचि सूत्रात् अच ग्रहणं सर्वत्र यथा अनुवर्तते तथा अत्रापि तत्र अनुवृत्तं स्यात् अच इति पदं पृथक्तया अच ग्रहणम् अत्र न करणीयम् इति भाष्याशयः अच इति प्रकृतम् अनुवर्तते क्व प्रकृतम् इको यणचि इति समाहितं भगवता भाष्यकारेण तत् एतस्य समाधानं वदति भाष्यकारः पूर्वं तत्र वार्तिककारः वार्तिकं कथयति तत्तु तस्मिन् प्रकृतिभावार्थं तत्तु द्वितीयम् अजग्रहणं तत्तु नाम द्वितीयम् अजग्रहणं वर्तते यत् तत् प्रकृतिभावार्थं प्रकृतिभावार्थम् इत्यस्य किं तात्पर्यं प्रकृतिभावः तु अनुवृत्ताद् अचः अपि भवितुमर्हेत् तदा उच्यते तस्मिन् न च पूर्वस्य प्रकृतिभावः यथा स्यात् किं तात्पर्यम् एतस्य तस्मिन् न च पूर्वस्य प्रकृतिभावः यथा स्यात् इत्यस्य किं तात्पर्यं वर्तते अत्र एतद् विषये अत्र तत्र प्रदीपकारः कथयति यस्मिन् अचि आदेशः विधीयते तस्मिन्नेव अचि परतः प्लुत प्रग्रह्याणां प्रकृतिभावः यथा स्यात् कः आदेशः भवति यतोहि प्रगृह्य इति संज्ञा प्लुत इति आदेशः प्रगृह्य संज्ञा या भवति सा तत्र अनिमित्तिकी वर्तते यदा अत्र सूत्रं वर्तते ईदुद्दे द्विवचनं प्रगृह्यम् एवं अधसोमात् एवं भूतानि यानि सूत्राणि किमपि निमित्तं विनैव ते प्रगृह्य संज्ञा विदधति अतः आदेशपदने तेस्य ग्रहणं न भवितुमर्हति किन्तु प्लुतकार्यं यद् वर्तते तत् क्वचिन् तत् आदेशरूपं वर्तते तत्र यत् आदेशरूपम् अत्र प्लुतकार्यं वर्तते तद्विषये अत्र अयं विचारः प्रवर्तितः वर्तते तत्र विचारयति यद्यपि अन्ये ये प्लुताः भवन्ति ते सर्वे निमित्तमादाय भवन्ति न वा भवन्ति तत्र किं कारणं वर्तते तत्र एवमस्ति यत् यथा ईचाक्रवर्मणस्य ईचाक्रवर्मणस्य इति यत् सूत्रं वर्तते तत्र ईकारः प्लुतः भवति अचि परे एवं रूपेण तत्र कथनं वर्तते एवमेव अन्येपि तत्र ये प्लुताः विहिताः केचन तत्र अचि परेपि भवन्ति इति कृत्वा तद्विषये अत्र एवं आदाय अत्र कथितं वर्तते यस्मिन् अचि परे आदेशः आदेश इति शब्दः तत्र प्लुत दिशा अत्र कथितः वर्तते तया रीत्या अत्र उच्यते तस्मिन् नचि यस्मिन् अचि आदेशः विधीयते तस्मिन् अचि परतः प्लुत प्रगृह्याणां प्रकृतिभावः भवति येन अन्यत्र तथा न भवेत् यथा अत्र एवं द्रष्टव्यम् जानु उ अस्य रुजति इति स्वरूपं वर्तते उ इति पृथक् पदं जानु इति पृथक् पदं
अत्र उ यः वर्तते सः अत्र अव्ययं भवति। तो जानु उ इत्यत्र अकः सवर्णे दीर्घ इत्यनेन सूत्रेण दीर्घे कृते सति जानु अस्य रुजति इति स्वरूपं भवति। अत्र जानु इत्यस्य अत्र नु घटका यः उकारः तत्र अन्तादिवच्च इति सूत्रेण अत्र आदिवत् भावात् तत्र निपातत्वम् अंगीकृत्य तस्य प्रगृह्य संज्ञा भवति। अनन्तरम् अत्र अनेन सूत्रेण प्लुत्प्रज्ञानित्यम् इत्यनेन प्रकृतिभावः भवति। यतो हि यत्र या निपातसंज्ञा सा वैकल्पिकी वर्तते। यदा निपातसंज्ञा न भवति तदा प्रगृह्यसंज्ञा न भवति। प्रगृह्यसंज्ञाभावात् अथवा तत्र प्रगृह्यसंज्ञा भवति तत्र पक्षे तावत् मय उयो बोवा इत्यनेन उ इत्यस्थाने वकारे कृते सति जान्वस्य रुजति इति भवति। अत्र कैयटः कथयति उय इति निपातः तस्य पूर्वेण सह एकादेशे कर्तव्यते अकारस्य निमित्तत्वाभावात्। अर्थात अकः सवर्णे दीर्घः इत्यस्य निमित्तं वर्तते जानु उ इति, न तु अस्य घटकः अकारः। तस्य निमित्तत्वाभावात् प्रकृतिभावाभावात् एकादेशः पूर्वं भवति। अनन्तरं तत्र आद्यद्भावेन आदेशः अत्र प्रगृह्यसंज्ञकः भवति। अनन्तरम् इको यणति यः यणादेशः प्रकृतिभावात् न भवति मय उयो वाव इति पक्षे वकारः भवति। तेन अत्र रूपद्वयं सिद्ध्यति इति कैयटः यथा अस्माभिः पूर्वमुक्तं तथा प्रतिपादितवान्। अत्र प्रश्नः भवति प्लुत प्रगृह्या अच नित्यम् इति सूत्रे अथ किमर्थं प्लुतस्य प्रकृतिभावः क्रियते? प्लुतस्य प्रकृतिभावः किमर्थं वर्तते? भाष्यकारः उत्तरति स्वरसन्धिर्मा भूतिति, अर्थात स्वरसन्धिरत्र न भवेत्। उच्यमानेपि तस्मिन् स्वरसन्धिः प्राप्नोति। अर्थात अत्र एतस्य यदा प्लुतः भाव जातः प्रगृह्य संज्ञा वा जातः, तो प्रगृह्य संज्ञा कृतेपि प्लुत कृतेपि अत्र स्वरसन्धिः प्राप्नोति। सह स्वरसन्धिः न भवेत् इति कृत्वा तथा चिन्तनं वर्तते। तदा उच्यते प्लुत विधानं यत् कृतं तेन प्लुत विधाना सामर्थ्यात् अत्र संधि कार्यं न भविष्यति। प्लुते कृते न भविष्यति, तथा प्लुत विधानं संजातं तेन प्लुत विधान सामर्थ्यादेव न स्यात्। तदा उच्यते एवं न, प्लुत विधानं यद् वर्तते यतो हि संधि कार्याणि यानि सन्ति स्वरसन्धि रूपाणि तानि षष्ठाध्याये कथितानि सन्ति। प्लुत विधानं यद् भवति तद्विधायकानि यानि सूत्राणि तानि अष्टमाध्यायस्य द्वितीय पादे कथितानि सन्ति। फलतः तद्दृष्ट्या प्लुतस्य असिद्धत्वात् प्लुताभावात् तत्र संधि स्यात् तन्न भवेत्। एतदर्थम् अत्र प्रकृतिविभावः क्रियते इति तात्पर्यं भवति। अग्रे तत्र समाधानं सम्यक्तया भवति। प्लुत प्रकृतिभाववचनं तु ज्ञापकम् एकादेशात् प्लुतः प्रतिषेधेन, प्लुतः विप्रतिषेधेन। यदयं प्लुतः प्रकृत्या इति प्रकृतिभावं शास्ति तद् ज्ञापयति आचार्यः एकादेशात् प्लुतः भवति विप्रतिषेधेन। अर्थात एकादेशापि प्राप्नोति प्लुतोपि प्राप्नोति। तत्र विप्रतिषेधेन एकादेशं प्रबाद्य अत्र प्लुतः भवति इति भाष्यकारः वदति इत्यर्थः। अग्रे तावत्
वार्तिककारः कथयति एकादेशात् प्लुतः विप्रतिषेधेन इति चेत् शालेन्द्रे अतिप्रसंगः। एकादेशात् प्लुतः विप्रतिषेधेन भवान् कथयति यदि एकादेशः विप्राप्नोति प्लुतो प्राप्नोति तर्हि प्लुतः एकादेशं विप्रतिषेधेन प्रवाद्य प्लुतस्य विधानं भवति भवान् इत्थं कथयति चेत् शालेन्द्रे अतिप्रसंगः। शालेन्द्रः इत्यत्र अतिप्रसंगः स्यात्। यतोहि शालायाम् इन्द्रः इति शालेन्द्रः, तो शालायाम् इन्द्रः इत्यत्र किं स्यात्? शालायाम् इन्द्रः, अत्र शालायाम् इन्द्रः शालेन्द्रः इत्यत्र अत्र प्रकृतिभावोऽपि प्राप्नोति, अथ च एकादेशो प्राप्नोति प्लुतोऽपि प्राप्नोति। तो अत्र प्लुते प्रकृतिभावात् एकादेशः न स्यात्, अतः एकादेशात् अत्र शालेन्द्रः इति पदस्य सिद्धिर्न स्यात् इति एतस्य आशयः। भाष्यकारः समादधाति न वा बहिरंगलक्षणत्वात् न वा अतिप्रसंगः। किं कारणं? बहिरंगलक्षणत्वात्। बहिरंगः प्लुतः, अन्तरंगः एकादेशः, असिद्धं बहिरंगमन्तरंगे। अत्र प्लुतः बहिरंगः, एकादेशः अन्तरंगः। कथम अन्तरंगः, किम् एतस्य स्वरूपम् इति विषये वयं तावत् अधुना कैयट ग्रन्थं पश्यामः। कैयटः एवं भूतः वर्तते यः भाष्यस्य उपरि अपि स्वीयं पृथक् विचारं प्रस्तौति। अत्र द्रष्टव्यम् न वा बहिरंगलक्षणत्वात् इति विषये कैयटः कथयति शालेन्द्रे एकादेशः अन्तरंगः प्लुतः दूरात् धूताद्यर्थापेक्षात्वात् बहिरंगः। एवं तु सति देवदत्त अत्र अन्वसि इति प्लुतैकादेशोर्विप्रतिषेधो नोपपद्यते। प्लुतस्य एक पदार्थाश्रयत्वात् अन्तरंगत्वात् एकादेशस्य तु बहुपदद्वयापेक्षात् बहिरंगत्वात् इति चिन्त्यमेतत्। अत्र पश्यतु, अत्र भाष्यकारः कथयति अत्र बहिरंगः प्लुतः, अन्तरंगः एकादेशः। भाष्यकारस्य मतं वर्तते यत् किं भवति, अंतर्भूत निमित्तकत्वम् अन्तरंगत्वम्, बहिर्भूत निमित्तकत्वम् बहिरंगत्वम्। अत्र प्लुतस्य अंतर्भूत निमित्तकत्वं वर्तते एकपदाश्रयत्वात्, तत्र निमित्तं तस्य एकत्रैव वर्तते। अथ च एकादेशस्य तत्र बहिर्भूत निमित्तकत्वं पदाद्वयाश्रयत्वात्, तर्हि अंतरंगः प्लुतः भवति, बहिरंगः एकादशः भवति इति यत् कथनं तच्चिन्तनीयं वर्तते। अतः भाष्यग्रन्थः अत्र चिन्तनीयः, अर्थात् उचितः नास्ति इति कैयटस्य आशयः। एतद्विषये अत्र नागेशः किञ्चित् कथयति। नागेशः यत्र यत्रापि भाष्यग्रन्थे आक्षेपः कैयटस्य वर्तते तत्र तस्य समाधानं विशेषरूपेण प्रस्तौति। नागेशः कथयति त्रैपादिका सिद्धत्वमेव न प्राप्तत्वान् अनेन बाध्यते न वा न बहिरंगा सिद्धत्वम् इति भावः। अर्थात् तत्र त्रैपादिका सिद्धत्वमेव न प्राप्त इति न्यायेन बाध्यते, अत्र अंतरंग बहिरंग भावः नास्ति इति तात्पर्यं वर्तते भाष्यकारस्य। चिन्त्यमित्यन्त्यमेतदिति यत् चिन्त्यमिति कथनं वर्तते तद्विषये अत्र कथयति एवञ्च अंतरंग बहिरंगयोः विप्रतिषेध योगेन विप्रतिषेधोक्तिः अत्र अयुक्तः। अत्र विप्रतिषेधः न कथनीयः। एतद्विषये येन नाप्राप्त इति न्यायेन त्रायपतिकत्वाभावः
त्रैपादिका सिद्धत्वा भाव इत्येव ज्ञापनीयः। अंतरंगत्वात् अत्र प्लुतः इति वक्तुम उचितम इति तात्पर्यम्। तो अंतरंगत्वाच्चात्र प्लुतः इति वक्तुम उचितम इति तात्पर्यम्। अर्थात एतद् विषये न प्राप्तिनायेन त्रैपादिका सिद्धत्वा भावः ज्ञाप्यते। अर्थात त्रैपादिका सिद्धत्वेनैव अत्र असिद्धत्वा भावः अत्र ज्ञाप्यते। नियेन न प्राप्तिति न्यायेन अपवादत्वात् एतत् कथनीयं। त्रैपादिका सिद्धत्वा भावः इति ज्ञाप्यते। अंतरंगत्वाच्चात्र प्लुतः इति अंतरंगत्वाच्चात्र प्लुतः इति वक्तुम् उचितम् इति तात्पर्यम्। परेतु प्लुतस्यापि वाक्यत्व संपादक पदांतर सापेक्षतया एकादेश समत्वमेव इति चिन्त्यमेव चिन्त्यमित्याह। तात्पर्यं किमस्ति? यद्यपि एकस्यैव पदस्य आश्रयणं भवति प्लुत विधाने, यथा दूरात् संबंधे वाक्यस्य टेः प्लुतः स्यात्, एवमेव सर्वत्र वा नामधेयस्य इति विषयेऽपि तादृशं वर्तते। एवं गुरोरनितोऽनन्तापेकैकस्य प्राचाम् इत्यापि केवलम् एकस्यैव पदस्य अत्र भवति। तद्रीत्या अत्र एकपदाश्रयत्वात् प्लुतः अंतरंगः भवति, एकादेशः बहिरंगः भवति। तर्हि कथं भाष्यकारेण प्लुतस्य अंतरंगत्वं प्लुतस्य बहिरंगत्वं एकादेशस्य अंतरंगत्वं कथितवान्? तद्विषये अत्र कैयटः कथयति एकादेशस्य पदद्वयम् आश्रयत्वात् बहिरंगत्वं, किन्तु प्लुतस्य एक पदाश्रयत्वात् बहिरंगत्वं यथुक्तं तन् उचितं नास्ति। कथं? प्लुत विधानं वाक्ये भवति। जय श्री राम। वाक्यस्य टेः या वाक्य घटकस्य केवलस्य शब्दस्य तस्य, यथा अत्र दूराद्धूते बहुधा संबोधने वाक्य यद् वाक्यं तस्य टेः प्लुतः भवति। हैहे प्रयोगे हैहे इत्यत्र वाक्य घटका यः हे इति है इति तस्य प्लुतः भवति। गुरोरनितोऽनन्तापेकैकस्य प्राचाम् इति दूराद्धूते यद् वाक्यं तस्य हृद् भिन्नस्य अनन्तस्यापि गुरोर्वा प्लुतः स्यात्, अत्र वाक्य घटकस्य एव पदस्य ग्रहणं भवति। तो वाक्य घटकस्य पदस्य आश्रयणत्वात् एक पदाश्रयत्वं स्वयमेव तत्र समाप्यते सर्वस्य वाक्यस्य अपेक्षत्वात्। तत्र अन्यानि पदान्यपि तत्र स्वीकृतानि भवन्ति। संधि विषये एकादेश विषये पदद्वय सापेक्षं वर्तते। पदद्वयं तत्र सापेक्षं, किन्तु वाक्ये यावन्ति पदानि तावन्ति सापेक्षानि भवन्ति। यद्यपि एक पदमपि वाक्यम् इति रीत्या एक पदमपि तथा भूतं भवितुम् अर्हति। यदा देवदत्त इत्येव वाक्यं तत्र वर्तते। वाक्यपदीये वाक्यकाण्डे यदा वाक्यविषये विचारः प्रवर्तते एक पदमपि वाक्यम् इति उक्तं वर्तते। तादृशम् एक पदम् आदाय एक पद सापेक्षः प्लुतः इति कृत्वा प्लुतः अंतरंगः अथ च पदद्वयापेक्षत्वात् एकादेशः बहिरंगः इत्युक्तिः वर्तते कैयटस्य वाक्यपदी दृष्टे। कैयटः यदुक्तवान् तत् समुचितः अनुचितः नास्ति। नागेशः यत् कथयति सामान्य वाक्यपक्षमादाय कथयति। सुप्तिगन्तचयं वाक्यं क्रिया वा कारकान्विता इति संपूर्णं वाक्यलक्षणम् आदाय कथयति। तद्रीत्या तस्य कथनम् उचितं भवितुमर्हति। किन्तु कैयटः यदुक्तवान् तद् एक पदमपि वाक्यम् इति रीत्या तादृशमेव पदम्
आदाय दूरात् भूते चेत् तथैव भवति। अन्यथा अत्र देवदत्त इति सामान्य रूपेण संबोधनं यत्र वर्तते तस्य वाक्यत्वमेव न सिद्ध्येते। यद्यपि लघु सिद्धांत कौमुद्यां सिद्धांत कौमुदी आगच्छ कृष्ण इति वाक्यं तत्र दत्तं वर्तते, तद्रीत्या आगच्छ कृष्ण इति वाक्यं वर्तते। सर्वं वाक्यं क्रियोपरि समाप्यते इति रीत्या, किन्तु एकपदमपि वाक्यम् इति सिद्धान्तः वाक्यपदीये वाक्यकाण्डे भर्तृहरिणा कथितं वर्तते, तद्रीत्या एतत् कथनमस्ति। तेन देवदत्त इत्यादौ तथा भूतस्यापि स्वरूपस्य ग्रहणात् कैयटोक्तिरपि चिन्तनीया नास्ति इति वक्तुं शक्यते। अतः केवलं पक्षभेदात् उभयोः तत्र कथनम् उचितं भवितुमर्हति इति रीत्या अत्र यद्यपि भाष्यकथनं यद्वर्तते तत्तु तत्र सुप्तिगन्तचयं वाक्यं क्रिया वा कार्यकान्विता इति वाक्यस्य यत् लक्षणं वर्तते, अथ च एतदेव लक्षणं पदसमूहो वाक्यम् अर्थसमाप्तौ इति कथनं वर्तते। नैयायिकानां तद्विषये एतत् चिन्तनं वक्तुं शक्यते। अस्तु तावत् एवं भूतः कश्चन महान् विचारः अत्र पृथक्प्रज्ञानित्यम् इति सूत्रे सञ्जातः। अधुना वयं पश्यामः आङ्गोनुनासिकच्छन्दसि सूत्रविषये। आङ्गोनुनासिकच्छन्दसि इति सूत्रविषये अत्र काशिकाकारः वदति आङ्गोचि परतः संहितायां छन्दसि विषये अनुनासिकादेशः भवति स च प्रकृत्या भवति। अर्थात् आङ्गोनुनासिकच्छन्दसि सूत्रे अचिपदस्य प्रकृतिभावपदस्य च अत्र अनुवृत्तिर्भवति। अत्र आंगः अचिपरतः संहितायाम् अर्थात् संहितायां विषये छन्दसि विषये अनुनासिकादेशः भवति, स च प्रकृतिभावं लघवते अर्थात् तत्र प्रकृतिभावः भवति। तत्र अभ्र आं अपः तो अभ्र आ अपः इति वाक्यं वर्तते। आ इति यः वर्तते सः अत्र आ इति आङ् वर्तते। तस्मात् अचिपरतः अपघटकस्य अकारस्य वर्तते। फलतः अत्र अनेन सूत्रेण अनुनासिकादेशः अत्र भवति, अर्थात् अनुनासिकस्य आ इत्यस्य स्थाने अनुनासिकः आ इति भवति इत्यर्थः। तेन अभ्र आं अपः इति भवति। तत्र यथा अनुनासिकादेशः भवति तत्समुचितः अत्र प्रकृतिभावो भी भवति। अभ्र आं अपः गभीर आं उग्रपुत्रे जिघांसतः इत्यं रूपेण अत्र सिद्ध्यते। अत्र छन्दसि विषये अत्र काशिकाकारः कथयति काशिकाकारः यत् कथयति केचित् तु आङ्गोनुनासिकच्छन्दसि बहुलं इत्यभिधीयते। अर्थात् सूत्रस्य रूपम् आङ्गोनुनासिकच्छन्दसि बहुलम् इति वर्तते केषाञ्चित् मतेन। तेन किमर्थम् एतत् कथनं वर्तते? तत्र एवमस्ति बाहुल्कात् क्वचित् एतस्य प्रवृत्तिर्न भवति। तेनेह न भवति इन्द्रो बाहुभ्याम् आतरत्, इन्द्रो बाहुभ्याम् आ अतरत् इति रूपं वर्तते। तो आ अतरित्यत्र आ इत्यस्य स्थाने अचि अतरत् घटकस्य अकारे परे अत्र अनुनासिक विधानं भवति। फलतः अत्र केवलं बाहुल्यग्रहणात् करणीयं वर्तते इत्थम् अत्र काशिकाकारः कथितवान्। यतो हि समयः अधिकः सञ्जातः, अस्मात् हेतोः अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।